गणनाथमनाथ बन्धु सिन्दूरपुर परिशोभित गण्डयुगं गम् उद्दण्ड विघ्न परिखण्डन चण्ड दण्ड माखण्डलादि सुरनायक वृन्द वन्द्यम् स्मरामि गणनाथमनाथ बन्धु सिन्दूरपुर परिशोभित गण्डयुगं गम् उद्दण्ड विघ्न परिखण्डन चण्ड दण्ड माखण्डलादि सुरनायक वृन्द वन्द्यम् सूर्यदेव मन्त्र स्मरामि खलु तत्सवितुर्वरेण्यं रूपं हि मण्डलं ऋचोऽथ तनूर्यञ्जूषी सामान्यस्य किरणा प्रभावादिहेतुं ब्रह्माहरात्मकमलक्ष्यमचिन्तरूपम् प्रातः स्मरामि खलु तत्सवितुर्वरेण्यं रूपं हि मण्डलं ऋचोऽथ तनूर्यञ्जूषी सामान्यस्य किरणा प्रभावादिहेतुं ब्रह्माहरात्मकमलक्ष्यमचिन्तरूपम् भगवान विष्णु मंत्र प्रातः स्मरामि भवभीतिमहारतिनाशं नारायणं गरुडवाहनं जनाभं महाभिभृतवरवारणमुक्तिहेतुं चक्रायुधं तरुणवारिजपत्रनेत्रम् भवभीतिमहारतिनाशं नारायणं गरुडवाहनमब्जनाभं महाभिभृतवरवारणमुक्तिहेतुं चक्रायुधं तरुणवारिजपत्रनेत्रम् भगवान् शिवमन्त्र प्रातः स्मरामि भवभीतिहरं सुरेशं गङ्गाधरं वृषभवाहनमम्बिकेशम् खट्वाङ्गशूलवरदाभयहस्तमीशं संसाररोगहरमौषधमद्वितीयम् प्रातः स्मरामि भवभीतिहरं सुरेशं गङ्गाधरं वृषभवाहनमम्बिकेशम् खट्वाङ्गशूलवरदाभयहस्तमीशं संसाररोगहरमौषधमद्वितीयम् मा दुर्गा मन्त्र प्रातः स्मरामि शरदिन्दुकरोज्ज्वलाभां सद्रत्नवन्मकरकुण्डलहारभूषाम् दिव्यायुधोर्जितसुनीलसहस्रहस्तां रक्तोत्पलाभचरणां भवतीं परेशाम् प्रातः स्मरामि शरदिन्दुकरोज्ज्वलाभां सद्रत्नवन्मकरकुण्डलहारभूषाम् दिव्यायुधोर्जितसुनीलसहस्रहस्तां रक्तोत्पलाभचरणां भवतीं परेशाम् प्रातः स्मरामि गणनाथमनाथ बन्धु सिन्दूरपुर परिशोभित गण्डयुगं गम्
विघ्न परिखण्डन चण्ड दण्ड माखण्डलादि सुरनायक वृन्दवन्द्यम् प्रातः स्मरामि गणनाथमनाथ बन्धुं सिन्दूरपुरपरिशोभितगण्डयुगुंहम् उद्दण्डविघ्नपरिखण्डन चण्डदण्डमाखण्डलादि सुरनायकवृन्दवन्द्यम् सूर्यदेव मन्त्र प्रातः स्मरामि खलु तत्सवितुर्वरेण्यं रूपं हि मण्डलं ऋचोऽथ तनूर्यञ्जूषि सामानि यस्य किरणा प्रभावादिहेतुं ब्रह्माहरात्मकमलक्ष्यमचिन्तरूपम् प्रातः स्मरामि खलु तत्सवितुर्वरेण्यं रूपं हि मण्डलं ऋचोऽथ तनूर्यञ्जूषि सामानि यस्य किरणा प्रभावादिहेतुं ब्रह्माहरात्मकमलक्ष्यमचिन्तरूपम् भगवान विष्णु मंत्र प्रातः स्मरामि भवभीतिमहारतिनाशं नारायणं गरुडवाहनमब्जनाभम् महाभिभृतवरवारणमुक्तिहेतुं चक्रायुधं तरुणवारिजपत्रनेत्रम् प्रातः स्मरामि भवभीतिमहारतिनाशं नारायणं गरुडवाहनमब्जनाभम् महाभिभृतवरवारणमुक्तिहेतुं चक्रायुधं तरुणवारिजपत्रनेत्रम् भगवान शिव मंत्र प्रातः स्मरामि भवभीतिहरं सुरेशं गंगाधरं वृषभवाहनमम्बिकेशम् खट्वाङ्गशूलवरदाभयहस्तमीशं संसाररोगहरमौषधमद्वितीयम् प्रातः स्मरामि भवभीतिहरं सुरेशं गङ्गाधरं वृषभवाहनमम्बिकेशम् खट्वाङ्गशूलवरदाभयहस्तमीशं संसाररोगहरमौषधमद्वितीयम् माँ दुर्गा मंत्र प्रातः स्मरामि शरदिन्दुकरोज्ज्वलाभां सद्रत्नवन्मकरकुण्डलहारभूषाम् दिव्यायुधोर्जितसुनीलसहस्रहस्तां रक्तोत्पलाभचरणां भवतीं परेशाम् प्रातः स्मरामि शरदिन्दुकरोज्ज्वलाभां सद्रत्नवन्मकरकुण्डलहारभूषाम् दिव्यायुधोर्जितसुनीलसहस्रहस्तां रक्तोत्पलाभचरणां भवतीं परेशाम् प्रातः स्मरामि गणनाथमनाथ बन्धुं सिन्दूरपुरपरिशोभितगण्डयुगुं उद्दण्डविघ्नपरिखण्डन चण्डदण्डमाखण्डलादि सुरनायक वृन्दवन्द्यम्
गणनाथमनाथ बन्धुं सिन्दूरपुरपरिशोभितगण्डयुगुंहम् उद्दण्डविघ्नपरिखण्डन चण्डदण्डमाखण्डलादि सुरनायकवृन्दवन्द्यम् सूर्यदेव मंत्र प्रातः स्मरामि खलु तत्सवितुर्वरेण्यं रूपं हि मण्डलं ऋचोऽथ तनूर्यञ्जूषी सामानि यस्य किरणा प्रभावादिहेतुं ब्रह्माहरात्मकमलक्ष्यमचिन्तरूपम् प्रातः स्मरामि खलु तत्सवितुर्वरेण्यं रूपं हि मण्डलं ऋचोऽथ तनूर्यञ्जूषी सामानि यस्य किरणा प्रभावादिहेतुं ब्रह्माहरात्मकमलक्ष्यमचिन्तरूपम् भगवान विष्णु मंत्र प्रातः स्मरामि भवभीतिमहारतिनाशं नारायणं गरुडवाहनमब्जनाभम् महाभिभृतवरवारणमुक्तिहेतुं चक्रायुधं तरुणवारिजपत्रनेत्रम् प्रातः स्मरामि भवभीतिमहारतिनाशं नारायणं गरुडवाहनमब्जनाभम् महाभिभृतवरवारणमुक्तिहेतुं चक्रायुधं तरुणवारिजपत्रनेत्रम् भगवान शिव मंत्र प्रातः स्मरामि भवभीतिहरं सुरेशं गंगाधरं वृषभवाहनमम्बिकेशम् खट्वाङ्गशूलवरदाभयहस्तमीशं संसाररोगहरमौषधमद्वितीयम् प्रातः स्मरामि भवभीतिहरं सुरेशं गङ्गाधरं वृषभवाहनमम्बिकेशम् खट्वाङ्गशूलवरदाभयहस्तमीशं संसाररोगहरमौषधमद्वितीयम् माँ दुर्गा मंत्र प्रातः स्मरामि शरदिन्दुकरोज्ज्वलाभां सद्रत्नवन्मकरकुण्डलहारभूषाम् दिव्यायुधोर्जितसुनीलसहस्रहस्तां रक्तोत्पलाभचरणां भवतीं परेशाम् प्रातः स्मरामि शरदिन्दुकरोज्ज्वलाभां सद्रत्नवन्मकरकुण्डलहारभूषाम् दिव्यायुधोर्जितसुनीलसहस्रहस्तां रक्तोत्पलाभचरणां भवतीं परेशाम् प्रातः स्मरामि गणनाथमनाथ बन्धुं सिन्दूरपुरपरिशोभितगण्डयुगुंहम् उद्दण्डविघ्नपरिखण्डन चण्डदण्डमाखण्डलादि सुरनायकवृन्दवन्द्यम् प्रातः स्मरामि गणनाथमनाथ बन्धुं सिन्दूरपुरपरिशोभितगण्डयुगुंहम्
मण्डलं ऋचोऽथ तनूर्यञ्जूषी सामान्यस्य किरणा प्रभावादिहेतुं ब्रह्माहरात्मकमलक्ष्यमचिन्तरूपम् प्रातः स्मरामि खलु तत्सवितुर्वरेण्यं रूपं हि मण्डलं ऋचोऽथ तनूर्यञ्जूषी सामान्यस्य किरणा प्रभावादिहेतुं ब्रह्माहरात्मकमलक्ष्यमचिन्तरूपम् भगवान् विष्णुमन्त्र प्रातः स्मरामि भवभीतिमहारतिनाशं नारायणं गरुडवाहनमब्जनाभम् महाभिभृतवरवारणमुक्तिहेतुं चक्रायुधं तरुणवारिजपत्रनेत्रम् प्रातः स्मरामि भवभीतिमहारतिनाशं नारायणं गरुडवाहनमब्जनाभम् महाभिभृतवरवारणमुक्तिहेतुं चक्रायुधं तरुणवारिजपत्रनेत्रम् भगवान् शिवमन्त्र प्रातः स्मरामि भवभीतिहरं सुरेशं गङ्गाधरं वृषभवाहनमम्बिकेशम् खट्वाङ्गशूलवरदाभयहस्तमीशं संसाररोगहरमौषधमद्वितीयम् प्रातः स्मरामि भवभीतिहरं सुरेशं गङ्गाधरं वृषभवाहनमम्बिकेशम् खट्वाङ्गशूलवरदाभयहस्तमीशं संसाररोगहरमौषधमद्वितीयम् मा दुर्गा मन्त्र प्रातः स्मरामि शरदिन्दुकरोज्ज्वलाभां सद्रत्नवन्मकरकुण्डलहारभूषाम् दिव्यायुधोर्जितसुनीलसहस्रहस्तां रक्तोत्पलाभचरणां भवतीं परेशाम् प्रातः स्मरामि शरदिन्दुकरोज्ज्वलाभां सद्रत्नवन्मकरकुण्डलहारभूषाम् दिव्यायुधोर्जितसुनीलसहस्रहस्तां रक्तोत्पलाभचरणां भवतीं परेशाम् प्रातः स्मरामि गणनाथमनाथबन्धुं सिन्दूरपुरपरिशोभितगण्डयुगं वम् उद्दण्डविघ्नपरिखण्डनचण्डदण्डमाखण्डलादि सुरनायकवृन्दवन्द्यम् प्रातः स्मरामि गणनाथमनाथबन्धुं सिन्दूरपुरपरिशोभितगण्डयुगं उद्दण्डविघ्नपरिखण्डनचण्डदण्डमाखण्डलादि सुरनायकवृन्दवन्द्यम् सूर्यदेवमन्त्र प्रातः स्मरामि खलु तत्सवितुर्वरेण्यं रूपं हि मण्डलं ऋचोऽथ तनूर्यञ्जूषी सामान्यस्य किरणा
प्रभावादिहेतुं ब्रह्माहरात्मकमलक्ष्यमचिन्तरूपम् प्रातः स्मरामि खलु तत्सवितुर्वरेण्यं रूपं हि मण्डलं रजोऽथ तनूर्यञ्जूषि सामानि यस्य किरणा प्रभावादिहेतुं ब्रह्माहरात्मकमलक्ष्यमचिन्तरूपम् भगवान विष्णु मंत्र प्रातः स्मरामि भवभीतिमहारतिनाशं नारायणं गरुडवाहनमब्जनाभम् महाभिभृतवरवारणमुक्तिहेतुं चक्रायुधं तरुणवारिजपत्रनेत्रम् प्रातः स्मरामि भवभीतिमहारतिनाशं नारायणं गरुडवाहनमब्जनाभम् महाभिभृतवरवारणमुक्तिहेतुं चक्रायुधं तरुणवारिजपत्रनेत्रम् भगवान शिव मंत्र प्रातः स्मरामि भवभीतिहरं सुरेशं गंगाधरं वृषभवाहनमम्बिकेशम् खट्वाङ्गशूलवरदाभयहस्तमीशं संसाररोगहरमौषधमद्वितीयम् प्रातः स्मरामि भवभीतिहरं सुरेशं गङ्गाधरं वृषभवाहनमम्बिकेशम् खट्वाङ्गशूलवरदाभयहस्तमीशं संसाररोगहरमौषधमद्वितीयम् माँ दुर्गा मंत्र प्रातः स्मरामि शरदिन्दुकरोज्ज्वलाभां सद्रत्नवन्मकरकुण्डलहारभूषाम् दिव्यायुधोर्जितसुनीलसहस्रहस्तां रक्तोत्पलाभचरणां भवतीं परेशाम् प्रातः स्मरामि शरदिन्दुकरोज्ज्वलाभां सद्रत्नवन्मकरकुण्डलहारभूषाम् दिव्यायुधोर्जितसुनीलसहस्रहस्तां रक्तोत्पलाभचरणां भवतीं परेशाम् प्रातः स्मरामि गणनाथमनाथ बन्धुं सिन्दूरपुरपरिशोभितगण्डयुगं वम् उद्दण्डविघ्नपरिखण्डनचण्डदण्डमाखण्डलादि सुरनायकवृन्दवन्द्यम् प्रातः स्मरामि गणनाथमनाथबन्धुं सिन्दूरपुरपरिशोभितगण्डयुगं उद्दण्डविघ्नपरिखण्डनचण्डदण्डमाखण्डलादि सुरनायकवृन्दवन्द्यम् सूर्यदेव मंत्र प्रातः स्मरामि खलु तत्सवितुर्वरेण्यं रूपं हि मण्डलं ऋचोऽथ तनूर्यञ्जूषि सामानि यस्य किरणा प्रभावादिहेतुं ब्रह्माहरात्मकमलक्ष्यमचिन्तरूपम्
तत्सवितुर्वरेण्यं रूपं हि मण्डलं रजोऽथ तनूर्यञ्जूषि सामानि यस्य किरणा प्रभावादिहेतुं ब्रह्माहरात्मकमलक्ष्यमचिन्त्यरूपम् भगवान विष्णु मंत्र प्रातः स्मरामि भवभीतिमहारतिनाशम् नारायणं गरुडवाहनमब्जनाभम् महाभिभृतवरवारणमुक्तिहेतुं चक्रायुधं तरुणवारिजपत्रनेत्रम् प्रातः स्मरामि भवभीतिमहारतिनाशम् नारायणं गरुडवाहनमब्जनाभम् महाभिभृतवरवारणमुक्तिहेतुं चक्रायुधं तरुणवारिजपत्रनेत्रम् भगवान शिव मंत्र प्रातः स्मरामि भवभीतिहरं सुरेशं गंगाधरं वृषभवाहनमम्बिकेशम् खट्वाङ्गशूलवरदाभयहस्तमीशं संसाररोगहरमौषधमद्वितीयम् प्रातः स्मरामि भवभीतिहरं सुरेशं गङ्गाधरं वृषभवाहनमम्बिकेशम् खट्वाङ्गशूलवरदाभयहस्तमीशं संसाररोगहरमौषधमद्वितीयम् माँ दुर्गा मंत्र प्रातः स्मरामि शरदिन्दुकरोज्ज्वलाभां सद्रत्नवन्मकरकुण्डलहारभूषाम् दिव्यायुधोर्जितसुनीलसहस्रहस्तां रक्तोत्पलाभचरणां भवतीं परेशाम् प्रातः स्मरामि शरदिन्दुकरोज्ज्वलाभां सद्रत्नवर्णमकरकुण्डलहारभूषाम् दिव्यायुधोर्जितसुनीलसहस्रहस्तां रक्तोत्पलाभचरणां भवतीं परेशाम् प्रातः स्मरामि गणनाथमनाथ बन्धुं सिन्दूरपुरपरिशोभितगण्डयुगं वम् उद्दण्डविघ्नपरिखण्डनचण्डदण्डमाखण्डलादि सुरनायकवृन्दवन्द्यम् प्रातः स्मरामि गणनाथमनाथबन्धुं सिन्दूरपुरपरिशोभितगण्डयुगं उद्दण्डविघ्नपरिखण्डनचण्डदण्डमाखण्डलादि सुरनायकवृन्दवन्द्यम् सूर्यदेव मंत्र प्रातः स्मरामि खलु तत्सवितुर्वरेण्यं रूपं हि मण्डलं रजोऽथ तनूर्यञ्जूषि सामानि यस्य किरणा प्रभावादिहेतुं ब्रह्माहरात्मकमलक्ष्यमचिन्त्यरूपम् प्रातः स्मरामि खलु तत्सवितुर्वरेण्यं रूपं हि मण्डलं रजोऽथ तनूर्यञ्जूषि
यस्य किरणा प्रभावादिहेतुं ब्रह्माहरात्मकमलक्ष्यमचिन्त्यरूपम् भगवान विष्णु मंत्र प्रातः स्मरामि भवभीतिमहारतिनाशम् नारायणं गरुडवाहनमब्जनाभम् महाभिभृतवरवारणमुक्तिहेतुं चक्रायुधं तरुणवारिजपत्रनेत्रम् स्मरामि भवभीतिमहारतिनाशम् नारायणं गरुडवाहनमब्जनाभम् महाभिभृतवरवारणमुक्तिहेतुं चक्रायुधं तरुणवारिजपत्रनेत्रम् भगवान शिव मंत्र प्रातः स्मरामि भवभीतिहरं सुरेशं गंगाधरं वृषभवाहनमम्बिकेशम् खट्वाङ्गशूलवरदाभयहस्तमीशं संसाररोगहरमौषधमद्वितीयम् प्रातः स्मरामि भवभीतिहरं सुरेशं गंगाधरं वृषभवाहनमम्बिकेशम् खट्वाङ्गशूलवरदाभयहस्तमीशं संसाररोगहरमौषधमद्वितीयम् माँ दुर्गा मंत्र प्रातः स्मरामि शरदिन्दुकरोज्ज्वलाभां सद्रत्नवन्मकरकुण्डलहारभूषाम् दिव्यायुधोर्जितसुनीलसहस्रहस्तां रक्तोत्पलाभचरणां भवतीं